काशीपञ्चकम्। मनोनिवृत्तिः परमोपशान्तिः सा तीर्थवर्या मणिकर्णिका च ज्ञानप्रवाहा विमलादिगङ्गा सा काशिकाहं निजबोधरूपा यस्यामिदं कल्पितमिन्द्रजालं चराचरं भाति मनोविलासं सच्चित्सुखैका परमात्मरूपा सा काशिकाहं निजबोधरूपा कोशेषु पञ्च स्वधिराजमाना बुद्धिर्भवानी प्रतिदेहगेहं साक्षी शिवः सर्वगतोऽन्तकर्ता सा काशिकाहं निजबोधरूपा काश्यां हि काशते काशी काशी सर्वप्रकाशिका सा काशी विदिता येन तेन प्राप्ता हि काशिका काशीक्षेत्रं शरीरं त्रिभुवनजननी व्यापिनी ज्ञानगङ्गा भक्तिश्रद्धा गयेयं निजगुरुचरणध्यानयोगः प्रयागः विश्वेशोऽयं तुरीयः सकलजन मनस्साक्षिभूतोऽन्तरात्मा देहे सर्वं मदीये यदि वसति पुनस्तीर्थमन्यत् किमस्ति इति श्रीमदादिशङ्कराचार्य विरचित काशीपञ्चकम्।